बटुक भैरव स्तोत्रम् भैरव ध्यान वन्दे बालं स्फटिक सदृशम् कुन्तलोल्लासी वक्त्रम् दिव्याकल्पैर्नवमणिमयैः किङ्किणीनूपुराढयैः दीप्ताकारम् विशदवदनम् सुप्रसन्नं त्रिनेत्रम् हस्ताब्जाभ्याम् बटुकमनिशम् शूलदण्डौ दधादनम् ॐ लं पृथ्वी तत्त्वात्मकं गन्धं श्रीमद् आपदुद्धारण बटुक भैरव प्रीतये समर्पयामि नमः। ॐ हम आकाश तत्त्वात्मकं पुष्पं श्रीमद् आपदुद्धारण बटुक भैरव प्रीतये समर्पयामि नमः। ॐ यं वायु तत्त्वात्मकं धूपं श्रीमद् आपदुद्धारण बटुक भैरव प्रीतये घ्रापयामि नमः। ॐ रं अग्नि तत्त्वात्मकं दीपं श्रीमद् आपदुद्धारण बटुक भैरव प्रीतये निवेदयामि नमः। ॐ संसर्व तत्त्वात्मकं ताम्बूलं श्रीमद् आपदुद्धारण बटुक भैरव प्रीतये समर्पयामि नमः। मूल स्तोत्र ॐ भैरवो भूतनाथ सच भूतात्मा भूतभावनः क्षेत्रज्ञः क्षेत्रपालस च क्षेत्रदाः क्षत्रियो विराट् श्मशानवासी मांसाशी खर्पराशि स्मरान्तकृत रक्तपाः पानपाः सिद्धः सिद्धिदाः सिद्धिसेवितः कंकालः कालाशमनाः कलाकाष्ठा तनुः कविः त्रिनेत्रो बहुनेत्रश्च तथा पिङ्गललोचनः शूलपाणिः खङ्गपाणिः कंकाली धूम्रलोचनः अबिरूरभैरवीनाथो भूतपो योगिनीपतिः धनदो धनहारी च धनवान् प्रतिभागवान् नागहारो नागकेशो व्योमकेशः कपालभृत कालः कपालमाली च कमनीयः कलानिधिः त्रिनेत्रो जलन् नेत्रस्त्री शिखि च त्रिलोकभृत त्रिव्रत तनयोडिम्भः शान्तः शान्त जनप्रिय बटुको बटुबेशश्च खट्वाङ्गवरधारकः भूताध्यक्षः पशुपतिर्भिक्षुकः परिचारकः धूर्तो दिगम्बरः शौर्यैर्हरिणः पाण्डुलोचनः प्रशान्तः शान्तिदः शुद्धः शङ्करप्रिय बान्धवः अष्टमूर्तिर्निरधीशश्च ज्ञानचक्षुस्तपोमयः अष्टाधारः षडाधारः शर्पयुक्तः शिखी सखः भूधरो भूधराधीशो भूपति भूर्धरात्मजः कपालधारी मुण्डी च नागयज्ञोपवीतवान् जृम्भणो मोहनः स्तम्भी मारणः शोभणस्तथा शुद्ध नीलाजन प्रख्य देहमुण्ड विभूषणः बलिभुग्बलि भुङ्गनाथो बालो बाल पराक्रम सर्वापततारणो दुर्गो दुष्टभूत निषेवितः कामी कलानिधिः कान्तः कामिनी वशीकृद्वशी जगत रक्षा करो नन्तो माया मंत्रोषधीमयः सर्वसिद्धि प्रदो वैद्यः प्रभ विष्णुरीति वही फलश्रुति अष्टोत्तरशतं नाम्नां भैरवस्य महात्मनः मया ते कथितं देवी रहस्य सर्वकामदम् य इदं पठते स्तोत्रं नामाष्टशतमुत्तमम् न तस्य दुरितं किञ्चिच्च भूतभयं तथा न शत्रुभ्यो भयं किञ्चित् प्राप्नुयान्मानवः क्वचित् पातकेभ्यो भयं नैव पठेत् स्तोत्रमतः सुधीः मारी भये राजभये तथा चौराग्निजे भये औत्पातिके भये चैव तथा दुःस्वप्नज भये बन्धने च महाघोरे पठे स्तोत्रमनन्यधिः सर्वं प्रसम्मायाति भयं भैरव कीर्तनात् क्षमा प्रार्थना
आवाहन न जानामि न जानामि विसर्जनम् पूजा कर्म न जानामि क्षमस्व परमेश्वर मंत्रहीनं क्रियाहीनं भक्तिहीनं सुरेश्वर माया यत पूजितं देव परिपूर्णं तदस्तु मे।